हरि ओं नमस्सर्वेभ्यः। ओं गं गणपतये नमः। प्रिय संस्कृत बान्धवाः, आरोग्य विषये एकस्मिन् विषये अद्य अवगमनाय प्रयत्नं कुर्मः। इदानीं तु ग्रीष्मकालः वर्तते। प्रायः फलेषु फलानां राजा आम्रफलमिति वर्तते। अतः सर्वैः आम्रफलं तु खाद्यते एव। सहजतया खादनात् परम् आम्रफलस्य बीजानि पातयन्ति। अधिकाः जनाः पातयन्ति एव। किन्तु तस्य अपेक्षया पातनस्य अपेक्षया बीजानि तथैव संस्थाप्य घण्टात्रय घण्टाचतुष्टय अनन्तरं बीजं त्रोटयित्वा तस्य अन्तः एकं भवति पुनः तदपि निष्कास्य तद् वयं यदा नारिकेलस्य लघु लघु खण्डनं कुर्मः तथा लघु लघु कर्तयित्वा यदि स्थालिकायां संस्थाप्य कञ्चित् कालम् आतपे यदि बहु लघु लघु कुर्मः चेत् गृहे व्यजनस्य अधः स्थापयामः चेदपि सम्यक् तानि सर्वाणि शुष्कीकृतानि भवन्ति। तानि वयं यदा आवश्यकं तदा मिश्रके योजयित्वा चूर्णं कर्तुं शक्नुमः। करण्डके संस्थाप्य यावदावश्यकं तावत् निष्कास्य समये चूर्णं कर्तुं शक्नुमः। एतेन लाभः कः इत्युक्ते अत्र विटमिन् B12 इति वर्तते। विटमिन् B12 प्राप्तिः अत्यन्तं काठिन्यं भवति। यदा विटमिन् B12 न्यूनता भवति तर्हि जनानां शिरोभ्रमणं पतनम् अपि भवति। अतः एतत्तु अत्यधिकजनानां तु विटमिन् B12 लोपः तु भवति एव। वयं तु आम्रफलानि खादामः, बीजानि तु तथैव लभ्यन्ते एव ग्रीष्मकाले। अतः तानि सर्वाणि बीजानि सम्यक् सङ्कलनं कृत्वा त्रोटयित्वा तस्य अन्तः यद् भवति तद् कर्तयित्वा शुष्कीकृत्य कण्डके संस्थाप्य प्रतिदिनम् एकचमसपरिमितं दुग्धे वा जले वा उष्णजले वा तक्रे वा योजयित्वा यदि पिबेम तर्हि अस्माकं कृते B12 निःशुल्कं लभ्यते। अतः अत्यन्तप्रमुखः विषयः एषः। अतः सर्वेपि प्रयतमानाः भवन्तु, सम्यक् तानि स्वीकृत्य तस्य उपयोगं कृत्वा लाभान्विताः भवन्तु इति वक्तुम् अहम् उत्साहे। नमस्सर्वेभ्यः।